व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुगप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्मिन् महाभाष्यव्याख्याने भवतां समेषां स्वागतं वर्तते। एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः राजकुमारश्चापि एतस्मिन् कार्यक्रमे सम्मन्यते। पूर्वदिने देवब्रह्मणोरनुदात्तः इति सूत्रविषये विचारः जातः आसीत्। तत्र अयं विचारः अभवत् यत् देवब्रह्मणोः अत्र केचन अनुदात्तम् इच्छन्ति। देवब्रह्मणोरनुदात्तत्वम् एके इति वार्तिकं भवति। एतस्य व्याख्यानं भाष्यकारः कृतवान्। देवब्रह्मणोरनुदात्तत्वमेके इच्छन्ति देवाः ब्राह्मणाः देवा इति वाक्यद्वयम्। अत्र कः पक्षः किं स्वरूपं यद्यपि एतस्य व्याख्यानं जातम् आसीत् तथापि अत्रापि किञ्चित् उच्यते। अत्र पक्षद्वयम्। देवा ब्रह्माणः इत्यत्र वैयधिकरण्यम्, अपरं यद् उदाहरणं देवा ब्राह्मणाः इति वर्तते तत्र सामानाधिकरण्यम्। एतस्मिन् विषये तत्र प्रश्नः भवति, देवा ब्रह्माणः अत्र वैयधिकरण्यं कथं स्यात्? यतो हि देवा इत्यपि बहुवचनान्तं पदं, ब्रह्माणः इत्यपि बहुवचनान्तं पदं, तद्दृष्ट्या समानविभक्तिकत्वात् समानवचनकत्वात् तत्र सामानाधिकरणं वर्तते एव। अतः वैयधिकरणं कथं स्यात् इति प्रश्नः भवति। तत्र वैयधिकरणविषये एव कश्चन पक्षः श्रेणीयः स्यात् इति। देवाः इति कस्यचित् वाक्यस्य अन्यस्य घटकं पदं वर्तते, एवं ब्रह्माणः इत्यपि कस्यचित् अन्यस्य वाक्यस्य घटकं पदं वर्तते। उभयोः अत्र सत्त्वात् उभयोः तत्र समानविभक्तिकत्वेपि तत्र समानवचनकत्वेपि तत्र परस्परं सम्बन्धाभावात् सामानाधिकरण्यं नास्ति इति वक्तुं शक्यते। तद्दृष्ट्या देवाः इत्यपि संबोधने एतत् पदं वर्तते, एवं ब्रह्माण इत्यपि संबोधने वर्तते। तेन षष्ठाध्याये पठितं यत् आमन्त्रितसूत्रं तेन देवाः इति पदं ब्रह्माण इति पदम् उभे पदे आद्युदात्ते भवतः। तेन तत्र वाग्घटकः यः आकारः, ब्रह्माण इत्यत्र मह घटकः णकारघटकः यः आकारः, एते सर्वे तत्र अनुदात्ताः भवन्ति। अनुदात्तं पदमेकवचनम् इति रीत्या यदा अनुदात्तं भवन्ति अनन्तरं ब्रह्माण तत्र देवा इत्यत्र वाग्घटकः आकारः उदात्ताद् अनुदात्तः स्वरितेन स्वरितः भवति। एवं ब्रह्माण इत्यत्रापि महाघटकः आकारः उदात्ताद् अनुदात्तः स्वरितेन स्वरितः भवति। एवं तत्र देवाः इति स्वरितान्तं पदं भवति, ब्रह्माण इति अनुदात्तान्तं पदं भवति। यदा सामानाधिकरण्यं वर्तते
सामानाधिकरण पक्षेपि अत्र किं भवति एतद् विषये यद्यपि देवाः ब्राह्मणाः सामानाधिकरणेपि देवाः इति पदं ब्रह्माण इति पदम् अत्रापि सामानाधिकरणपक्षेपि तत्र साष्ठस्य आमन्त्रितसूत्रेण पदद्वयम् आद्युदात्तं भवति तथैव योजनात्रापि कर्तुं शक्यते किन्तु एकं सूत्रं वर्तते विभाषितं विशेषवचने बहुवचनम् इति पक्षे तत्र देवाः इत्यस्य पदस्य अविद्यमानवद्भावात् पक्षे तत्र ब्रह्माणः इति यत् पदं तत् आष्टमिकं यत् आमन्त्रितस्य सूत्रं तेन सर्वानुदात्तं भवति तेन अत्र अनुदात्तविधानस्य आवश्यकता न जायते इति एवं रूपेण प्रतिपादितं भवति। अर्थात् कैयटमते देवा ब्राह्मणः इति प्रथमं यत् पदं वैयाधिकरणे पक्षः यत्र वर्तते पूर्वस्य आमन्त्रितस्य इति तत्र अविद्यमानोद्भावात् द्वयोः अपि पदयोः आमन्त्रिताद्युदात्तत्वे शेषनिघाते स्वरितत्वे च कृते अत्र अनेन एतस्य सूत्रस्य देव ब्रह्मणोर अनुदात्त इति सूत्रस्य आवश्यकता भवति तेन अन्त्यः वर्णः अनुदात्तः भवति तस्मिन् पक्षे सूत्रस्य चरितार्थः भवति किन्तु सामानाधिकरणे पक्षे विभाषितं विशेषवचन बहुवचन इति पक्षे विद्यमानत्वात् तत्र आष्टमिकेन आमन्त्रितसूत्रेण ब्रह्माणः इति पदस्य सर्वानुदात्तत्वात् अनुदात्तविधानस्य आवश्यकता नास्ति अतः एतत् सूत्रं सामानाधिकरणे प्रप्रोक्षते इति प्रतिपादितवान् कैयटः। नागेशभट्टः एतस्मिन् विषये किञ्चित् अन्यत् वक्ति। सः कथयति यत् देवब्रह्मणोर्मध्ये ब्रह्मण शब्दस्य अनेन अनुदात्तत्वमेकीति वैयाकरणवादिनः इच्छन्ति सामानाधिकरणपक्षे दे इत्येकः एव उदात्तः देव इति एकः उदात्तः भवति अन्ये सर्वे तत्र अनुदात्तः भवन्ति अर्थात् वाग्घटकः आकारोऽपि अनुदात्तः भवति तस्य उदात्तानुदात्तस्वरितेन स्वरितत्वं जायते ब्रह्माणः इति पदं सर्वानुदात्तं भवति आष्टमिकेन आमन्त्रितस्य इति सूत्रेण। अत्र इदमेव ध्वनयितं द्विः पाठः उदाहरणस्य इति बोध्यम् इति प्रतिपादयति। केचित्तु इत्यनेन किञ्च स्वकीयं विचारं तत्र प्रस्तौति नागेशभट्टः कथयति केचित्तु वेदार्थस्य अव्यवस्थितत्वे मानाभावात् इदं चिन्त्यं किंच पक्षे विद्यमानत्वे पक्षे अविद्यमानत्वस्यापि सत्वेन ब्र इत्यस्य उदात्तस्य अग्रिमस्य अनुदात्तस्य श्रवणस्य सूत्रम् आवश्यकमेव। अर्थात् अत्र वेदार्थस्य अव्यवस्थितत्वे मानाभावात् देवा ब्रह्माणा इत्यत्र यः अर्थः वेदे स्वीकृतः वर्तते स एव अर्थः सर्वदैव भवति तत्र कश्चन अन्यः अर्थः नैव आगच्छति। अतः वेदार्थस्य तत्र अव्यवस्थितत्वे किञ्चित् प्रमाणं नास्ति अतः अत्र सामानाधिकरणं भवति वैयाधिकरणं वा भवति इति विषये यच्चिन्तनं वर्तते तत् समीचीनं नास्ति। अर्थात् समानाधिकरणं चेत् समानाधिकरणमेव वैयाधिकरणं चेत् वैयाधिकरणमेव कदाचित् वैयाधिकरणं भवति कदाचित् सामानाधिकरणं भवति इति विषये किञ्चित् प्रमाणं नास्ति वेदार्थस्य व्यवस्थितत्वात् इति कथनं भवति नागेशभट्टस्य। तर्हि सूत्रस्य चरितार्थः कथं स्यात् इति विषये कथयति किंच विद्यमानत्वेपि अर्थात विद्यमान पक्षेपि विद्यमान पक्षः कः सामानाधिकरण पक्षः तो विद्यमानत्वेपि पक्षे अविद्यमानत्वस्यापि सत्वेन
यतो हि विभाषितं विशेषवचने बहुवचनम् इति सूत्रेण विद्यमानवत्वमपि पक्षे भवति। एकस्मिन् पक्षे अविद्यमानत्वम्, एकस्मिन् पक्षे विद्यमानत्वम्। यस्मिन् पक्षे अविद्यमानत्वं नास्ति तस्मिन् पक्षे तु तत्र तस्य विद्यमानत्वं नास्ति तस्मिन् पक्षे एतत् सूत्रस्य चर्चा भवितुमर्हति। तदर्थम् एतत् सूत्रं स्यात्। किञ्च विद्यमानत्वेऽपि पक्षे अविद्यमानत्वस्यापि सत्त्वेन ब्र इत्यस्य उदात्तत्वस्य अग्रिमसनुदातश्रवणाय सूत्रम् आवश्यकमेव। भाष्यं तु विभाषानुवृत्तिफलकमेव। तथा च पक्षे आमन्त्रिस्वरण आदितात्वस्य देवशब्दस्य ब्रह्मशब्दस्य च अन्ते अनेन अनुदात्तः स्वरितस्य तु दात्त इत्यस्यैव अयम् अपुपादः। पचति इत्यत्र सुप् तु तत्र अनुदात्तः। अर्थात् सुप् यः भवति ब्रह्माणः अत्र जस् विभक्तिः, देवाः इत्यत्रापि जस् विभक्तिः, तत्र अनुदात्तः सुप् इत्यनेन अनुदात्तत्वं भवति। पक्षान्तरे तु पूर्वसूत्रेण अन्तेऽपि उदात्ते एकश्रुति दूरात् इत्यनेन एकश्रुति भवति। अतएव श्रुति पक्षे संबुद्धि पदार्थ निरूपणावसरे देववर्णः इत्यत्र एकश्रुति उक्ता भाष्ये इदं च सूत्रं वृत्तौ एवं व्याख्यातौ सर्वब्रह्मणा देवा ब्राह्मण इति पठ्यते। पूर्वेण स्वरितस्य उदात्तत्वे प्राप्ते अनेन तस्य अनुदात्तः विधीयते। एकश्रुति सूत्रोदाहृतं देवा ब्राह्मणाः सुब्रह्मण्य निगदस्थातिरिक्तमेव इति विषये किमपि प्रमाणं नास्ति इति विचार्यते। अत्र कः पक्षः ज्यायान् इत्यपि विचारः करणीयः। यतो हि अत्र नागेशभट्टः प्रदीपपक्षं निराकरोति चिन्त्यमित्यनेन। अत्र कश्चन विचारः करणीयः। भाष्यस्य यादृशं स्वरूपं वर्तते तस्य तात्पर्यं कैयटेन सम्यक्तया उपस्थापितम्। नागेशस्य कथमपि सूत्रकरणम् आवश्यकम् इद्योतनाय वर्तते, अर्थात् सूत्रश्चारितार्थः वर्तते इत्यपि विचारयति। किन्तु इत्यपि भाष्यस्य एके इति कथनेन तत्पक्षे अरुचेः सत्त्वात् पूर्वपक्षे सर्वेषां सम्मतेः सत्त्वात् तत्पक्षे च सूत्रम् आवश्यकम् इति बोध्यम्। तात्पर्यं वर्तते भाष्यकारः देवब्रह्मणो अनुदात्तत्वम् एके इच्छन्ति। एके इति कथनस्य स्वारस्यं नैव पूर्यते नागेशभट्टमतेन। कथम्? एके इति कथनेन पक्षद्वयं स्वयमेव आगच्छति। एकः पक्षः भिन्नः, अपरः पक्षः भिन्नः। कस्य पक्षः प्रथमः, कस्य पक्षः द्वितीयः इति विषये चेत् कैयटरीत्या न विचार्यते तर्हि पक्षद्वयस्य उपस्थितिरेव नास्ति एक इति कथनेन। अन्यथा विभाषितं विशेषवचने बहुवचनम् इति रीत्या अत्र एक इति कथनं न स्यात्, पक्षे इति स्यात्। देवब्रह्मणोरनुदात्तत्वं पक्षे एवं तत्र स्यात्। अत्र एके तत्र सिद्धान्तभिन्नता वर्तते। एक इति कथनेन इत्थमेव श्रूयते, तत्र सूच्यते यत् एकः सिद्धान्तः वर्तते सामानाधिकरण्यस्य, एकः सिद्धान्तः वर्तते वैयधिकरण्यस्य। वैयधिकरण्य सिद्धान्ते एतत्सूत्रश्चरितार्थः सम्यक्तया भवति, सामानाधिकरणपक्षे सूत्रश्चरितार्थः भवति इत्येव पक्षः श्रूयते। किन्तु एकं यत् कथनं वर्तते नागेशभट्टस्य यत् तत्र वेदार्थस्य अव्यवस्थितत्वे मानाभावादिदं चिन्त्यमिति, तत्तु वास्तविकदृष्ट्या शोभनमे प्रतीयते। किन्तु वेदार्थस्य प्रयोजनं भिन्नं भिन्नं भवति। वेदार्थस्य
तत्र विचारः तस्य प्रयोगः वेदस्य प्रयोगः वेदमन्त्रस्य प्रयोगः तत्र विनियोगाधीनः भवति। यथा धूरसि धूरवन्तम् इति मन्त्रः वर्तते, एतस्य मन्त्रस्य पूजाविशेषे तत्र धूपदाने विनियोगः भवति। अन्यत्र यागविशेषे शकटस्पर्शने विनियोगः भवति। यदा तस्य मन्त्रस्य एकः एव अर्थः स्यात् तर्हि एकस्मिन्नेव प्रयोगे तस्य मन्त्रस्य विनियोगः स्यात्, प्रयोगान्तरे तस्य विनियोगः न स्यात्। तो मंत्र विनियोगादेव अर्थस्यापि स्वरूपं भिन्नं भवति इति वक्तुं शक्यते। अतएव वेदार्थ निर्धारण विषये अंगानाम् उपयोगिता वर्तते। विनियोग विधानं केन भवति? तत्र कल्परूपांगेन भवति। यदा अत्र गृह्यसूत्रम् एवमेव श्रौतसूत्रम्, श्रौतयाग विषये श्रौतसूत्रैः तत्र विनियोग परिकल्पनं क्रियते। एवमेव तत्र गृह संबंधी यत् कार्यं तस्मिन् विषये मंत्राः प्रयुज्यन्ते, तत्र विनियोग विधानं गृह्यसूत्रेण भवति इति कृत्वा तद्रीत्यैव अर्थस्य परिकल्पनं भिन्नं भिन्नं भवति। तो एवं अर्थस्य व्यवस्थिते विनियोगस्य प्रयोजकत्वात् अत्र वेदार्थस्यापि भिन्नता कदाचित् भवति। एवं रीत्या यदा देवाः ब्रह्माणः इत्यत्र तत्र विनियोग विषये तेषां भिन्न रीत्या चेत् पदानाम् अर्थ निर्धारण विषये विचारः क्रियते, तदा कदाचित् वैयधिकरण्यमपि भवति, कदाचित् समानाधिकरण्यमपि भवति। अतः वेदार्थस्य व्यवस्थितत्वात् अत्र वेदार्थस्य अव्यवस्थितत्वे माना भवति चिन्तम् इत्यत् कथनं वर्तते। नागेशस्य तत् शोभनं नैव प्रतीयते। अतः अत्र अयमेव विचारः शोभनः, यत्र एकः तत्र सिद्धान्तः वैयधिकरण्यरूपः, अपरः सिद्धान्तः समानाधिकरण्यरूपः। वैयधिकरण्यसिद्धान्ते एतत्सूत्रस्य चरितार्थः भवति, सामानाधिकरणसिद्धान्ते सूत्र एतस्य चरितार्थः न भवति। अयमेव विषयः तत्र शब्दकौस्तुभकारः विद्योतनकारश्च तत्र कैयटपक्षमेव अंगीकृत्य एतौ अपि विद्वांसौ एवमेव तत्र प्रतिपादितवन्तौ। अतः अत्र कैयटपक्षः एव सम्यक् साधु प्रतीयते इति वक्तुं शक्यते। अपरं सूत्रं वर्तते यत्र विचारः अद्य प्रधानतया करणीयः वर्तते, स्वरिता संहितायां मनुदात्तानाम्। एतत् सूत्रं किं विदधाति एतस्मिन् विषये पूर्वं चिन्तनीयम्। अत्र एतत् सूत्रं कथयति संहितायां विषये स्वरितात् परेषाम् अनुदात्तानाम् एकश्रुतिर्भवति। अत्र एतस्य किं तात्पर्यम्? संहितायां विषये इति लिखितं वर्तते। यत्र संहितायाः विषयः भवति अत्र तो हि भवन्तः सर्वे जानन्ति एव यत् वेदमन्त्राणां सामान्येन तत्र पाठद्वयम् आवश्यकं भवति। एकः संहितः पाठः, अपरश्च पदपाठः। पदपाठविषये पदानां स्वातन्त्र्येण स्वरविधानं जायते, किन्तु संहिता पाठे तत्र
क्वचित् तत्र भिन्नतापि भवति। तस्मिन् विषये एव एतानि सूत्राणि आवश्यकानि भवन्ति। यथा उदात्तादनुदात्तस्य स्वरितः इति सूत्रं वर्तते, एवमेव तत्र सूत्रं भवति स्वरिते वानुदात्ते पदादौ एकादेशुदात्तेनुदात्तः। एतानि सूत्राणि सर्वाणि संहिता विषये तत्र आवश्यकानि भवन्ति। एव उदात्तस्वरितयोर्यणः अनुदात्तस्य एवं एतेषां सूत्राणाम् आवश्यकता जायते। तत्रैव एतदपि सूत्रं वर्तते स्वरितात् संहितायाम् अनुदात्तानां, स्वरितात् परेषाम् अनुदात्तानां संहितानाम् एकश्रुतिर्भवति। अत्र प्रयोगः सिद्धान्तकौमुद्याम् अथ च काशिकायां दत्तं वर्तते, इमं मे गंगे यमुने सरस्वती शुतुद्रि। अत्र मे इति पदं वर्तते, तस्मात् पराणि पदानि सन्ति गंगे यमुने सरस्वती शुतुद्रि। फलतः आष्टमिकेन आमन्त्रितस्य इति सूत्रेण गंगे यमुने सरस्वती शुतुद्रि एते सर्वेपि शब्दाः संबोधन विभक्त्यन्तः सर्वेपि सर्वानुदात्ताः भवन्ति। किन्तु अत्र इमम् इति पदं यत् वर्तते तत्र इमम् इति पदं भवति अन्तोदात्तः। तस्मात् परः मे इति यत् पदं वर्तते अनुदात्ते सर्वपादात् इति सूत्रेण अनुदात्तं भवति। अनन्तरम् उदात्तादनुदात्तस्य स्वरितः इति सूत्रेण मे इति पदं स्वरितं भवति। तस्मात् पराः एते समेपि शब्दाः गंगे यमुने सरस्वती इति एवं भूताः सर्वेपि सर्वानुदात्ताः सन्ति। तत्र इदं सूत्रं प्रवर्तते स्वरितात् परेषाम् अनुदात्तानां। तो स्वरितात् पराः अनुदात्ताः के सन्ति? गंगे यमुने सरस्वती शुतुद्रि। एते सर्वेपि तत्र अनेन सूत्रेण तत्र एतेषाम् एकश्रुतिर्भवति। संहितायाम् एकश्रुतिः जायते। तत्र एकश्रुतिः किं रूपा किं च स्वरूपम् एकश्रुतेः भवति इति विषये पश्चात् वदिष्यामि। तत्र एकं सूत्रम् अग्रे आगच्छति, उदात्तस्वरितपरस्य सन्निकरः इति विषये तत्र एतस्य विषये विचारः भविष्यति। अत्र एवमेव अन्यत्रापि एवं भूताः विषयाः सन्ति यत्र एतत्सूत्रं प्रवर्तते। अत्र कश्चन विचारः भगवता भाष्यकारेण कृतः वर्तते यत् स्वरिता संहितायाम् अनुदात्तानाम्। अत्र अनुदात्तानाम् इति बहुवचनं किमर्थम्? स्वरिता संहितायाम् अनुदात्तस्य इति स्यात्। अत्र अनुदात्तानां यद् बहुवचनं वर्तते तदा यादृशं स्वरूपम् उच्चरितं भवति तादृशमेव स्वरूपं विवक्ष्यते। यतोहि एकत्व विवक्षायाम् एकवचनं, द्वितीयविवक्षायां द्विवचनं, बहुत्व विवक्षायां बहुवचनं भवति। यदा बहुत्व विवक्षायां बहुवचनं भवति अनुदात्तानाम् इत्युक्तेः सत्वात् यत्र अनेके वर्णाः अनुदात्ताः स्युः तत्रैव एकश्रुति विधानं स्यात्। यत्र द्वौ अनुदात्तौ भवतः अथवा एकः अनुदात्तः भवति तत्र एतस्य सूत्रस्य प्रवृत्तिर्न स्यात्। अयमेव पक्षः अत्र उपस्थाप्यते वार्तिककारेण। स्वरिता संहितायाम् अनुदात्तानाम् इति चेत् द्वयोः द्वैकयोः अर्थात द्वयोः एकस्य च एकश्रुति अवचनम् अर्थात एकश्रुति विधानं तत्र न स्यात्।
भाष्यकारः व्याख्या तथैव स्वरिता संहितायाम् अनुदात्तानाम् इति चेत् द्वेकयोः श्रुत्यं वक्तव्यम् अर्थात् द्वयोः तत्र अनुदात्तयोः यत्र स्वरूपं वर्तते तत्रापेकश्रुतिविधानं स्यात् यत्र एकः एव अनुदात्तः भवति तत्रापेकश्रुतिः स्यात् तदर्थं किञ्चित् अन्यत् वचनं करणीय तो हि अनेन वचनेन तस्य गतार्थः न भवितुमर्हति यथा आग्निवेश्यः इति शब्दः आग्निवेश्यः पचति इति शब्दः वर्तते तो आग्निवेश्यः पचति इति विषये एवमस्ति अग्निवेश इति शब्दः वर्तते अग्निवेशस्य गोत्रापत्यम् आग्निवेश्यः गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययो भवति तेन आग्निवेश इति उच्यते आग्निवेश इति शब्दः अत्र इत् प्रत्ययान्तत्वात् इनित्यादिनित्येन सूत्रेण आद्युदात्तः भवति तेन आग्निवेश्यः इत्यत्र आह आकारः यः भवति स उदात्तः भवति तत्र ग्नि इत्यत्र इकारः वे इत्यत्र एकारः य घटकः अकार एते सर्वेपि उदात्ता तत्र अनुदात्तं पदमेकं वर्तते सूत्रेण तत्र सर्वे अनुदात्तः भवन्ति अनन्तरम् उदात्तादनुदात्त स्वरितः इति सूत्रेण नि घटकः इकारः स्वरितः भवति तस्मात् स्वरितात् परौ वे घटकः एकारः यकार घटकः आकारः एतौ अनुदात्तौ भवतः अत्र द्वौ अनुदात्तौ भवतः द्वौ अनुदात्तौ स्वरितात् परौ भवतः अनयोः तत्र एकश्रुतिविधानं न भवितुमर्हति एवं पचति इत्यत्र पचति इत्यत्र पच धातु शप प्रत्ययः तिप् प्रत्ययः तिप् प्रत्ययः शप प्रत्ययश्च एतौ उभौ अपि अनुदात्तौ सुप्पितौ इति सूत्रेण अनुदात्तौ भवतः पच घटकः प घटकः आकारः धातु इति सूत्रेण उदात्तः भवति तेन अत्र शप घटकः यः आकारः सः उदात्तादनुदात्त स्वरित सूत्रेण स्वरितः भवति तेन ति घटकः इकारः तत्र अनुदात्तः भवति अत्र स्वरितात् परः एकः एव अनुदात्तः वर्तते अत्रापि एकश्रुतिविधानस्य तत् वचनान्तरं कल्पनीयम् अत्र उभयत्रापि अयं दोषः प्रवर्तते प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति अर्थात् यदा अत्रापि स्वरितात् परौ अनुदात्तौ भवतः या स्वरितात् परः अनुदात्तः भवति फलतः स्वरितात् संहितावनुदात्तानाम् इति सूत्रेण अत्र एकश्रुतिविधानं कथं न भवितुमर्हति उत्तरं भवति बहुवचननिर्देशात् अत्र बहुवचनस्य निर्देशः उदात्तानाम् अनुदात्तानाम् इति बहुवचनं वर्तते बहुवचनेन अयं निर्देशः तेन बहुवचनानाम् एकश्रुत्यं स्यात् द्वेकयोर्न स्यात् यत्र स्वरितात् पराः अनेके अनुदात्तः भवन्ति तत्र तो एतत्सूत्रस्य एकश्रुतिविधानाय प्रवृत्तिः स्यात् यत्र द्वयोः अनुदात्तयोः स्थितिः एकस्य वा अनुदात्तस्य तत्र एतत्सूत्रस्य प्रवृत्तिरेव स्यात् एवम् अत्र विचारः भवति अत्र विषये अग्रे भाष्यकारः विचारयति नैष दोषः अत्र कश्चन दोषः नास्ति कथं नात्र बहुवचनेन निर्देशः तन्त्रम् किं तात्पर्यम् एतस्य वाक्यस्य अत्र बहुवचने निर्देशः तन्त्रं न बहुवचनेन यः निर्देशः वर्तते तत् तन्त्रम् अर्थात् प्रधानं नास्ति अर्थात् तत्र बहुवचनं केवलं पदसाधुत्वाय वर्तते तत्र बहुवचनं विवक्षितं न भवति एतत् कथनं सम्यक् एतत् न प्रतीयते यतोहि बहुषु बहुवचनम् इति सूत्रेण यत्र बहुवचनस्य नियमनं भवति तत्र बहुत विवक्षायामेव भवति तर्हि बहुवचन निर्देशात् तन्त्रं तु भवत्येव
तर्हि तत्र तंत्रम नास्ति इति कथनं कथम अत्र वर्तते। कथम पुनस्तेनैव नाम निर्देशः क्रियते तच्च अतंत्रं स्यात् यतो बहुवचन निर्देशः भवति बहुत विवक्षामेव बहुवचनस्य तत्र नियमनं जायते कथम तत्र अतंत्रं भवितुमर्हति अप्रधान्यं तत्र अप्रधान्यं भवति सः निर्देशः प्रधानं कथं स्यात्। भाष्यकारः उत्तरति तत्कारी च भवांस्तद्वेषी च। एतद् वाक्यं यत् स्पष्टतया नोक्तं वर्तते तत्कारी च भवान् तद्वेषी च। किं तात्पर्यम् एतस्य? कैटः प्रतिपादयति असत्यां बहुत संख्यायां बहुवचनमेव न स्यात् यत् यावत् बहुत विवक्षा न भवति तावत् बहुवचन निर्देशः न भवितुमर्हति। अतः बहुत्वस्य विवक्षां विधायैव बहुवचनस्य निर्देशः भवति इत्तत्कारी च इत्यस्य तात्पर्यम्। अर्थात बहुत विवक्षायां बहुवचनस्य सत्त्वात् तत्र बहुवचने निर्देशः वर्तते किन्तु न अत्र निर्देशः तन्त्रम्। किन्तु अत्र वाक्ये यः बहुवचने निर्देशः भवत् वर्तते सः प्राधान्येन निर्दिष्टः नास्ति केवलं पदसाधुत्वाय निर्दिष्टः वर्तते। तो इति वचनेन तद अविवक्षितं भवति इति तद्विरोधः। अदेव तद्वेषी च द्वेषिणां विरोधः। तत्र पदसाधुत्वाय बहुत विवक्षा क्रियते किन्तु अर्थ विवेचन विषये बहुत्वस्य अत्र अनावश्यकत्वात् तस्य प्राधान्यं न स्वीकृते तद्वेषी इत्यस्य रूपं जायते। एवं तत्कारी च तद्वेषी इति पदयोः तात्पर्यम् आगच्छति। फलतः पदसाधुत्वाय बहुत विवक्षा भवति बहुवचन निर्देशः जायते किन्तु अर्थ विवक्षायां तस्य प्राधान्यं न स्वीक्रियते तद्वेषी च इत्यस्य तात्पर्यम् आगच्छति। तत्र बहुवचनं कथं निर्दिष्टः स्यात् यतो हि बहुत विवक्षायामेव यदा भवति तर्हि बहुत विवक्षा तु स्यादेव तदैव बहुवचनस्य विधानं स्यात्। यदा बहुत विवक्षां बहुवचन निर्देशः तत्र विधानं भवति तर्हि तस्य तन्त्रत्वमपि स्यात्। अतन्त्रत्वं कथं भवति? एतस्य विषये सम्यक्तया भाष्यकारः विवेचयति। नान्तरीयकत्वात् अत्र बहुवचने निर्देशः क्रियते। नान्तरीयकत्वम् इत्यस्य किं तात्पर्यम्? येन विना यत् अनुपपन्नं तत्तस्य नान्तरीयकम्। अत्र बहुत्व विवक्षां विना बहुवचन निर्देशस्य अनुपपन्नत्वात् नान्तरीयतया बहुत्व विवक्षा क्रियते तेन बहुवचनम् अत्र जायते। तो नान्तरीयत्वात् बहुवचने निर्देशः क्रियते। अवश्यं कयाचित् विभक्त्या केनचित् वचनेन निर्देशः कर्तव्यः। अविभक्तिं न प्रयुञ्जीत इति कश्चन निर्देशः भवति भाष्यकारस्य। सर्वाणि पदानि सविभक्तिकानि एव प्रयुज्यन्ते तदैव तत्र साधुत्वम् आयाति। शास्त्रेषु लोकेषु च सर्वत्र। तो यदा अनुदात्तानाम् इति शब्दः प्रयुज्यते तस्य तत्र प्रयोगः निर्विभक्तिकं न भवितुमर्हति इति कृत्वा अत्र बहुवचन निर्देशं कथंचित् मत्वा नान्तरीयकतया बहुवचन निर्देशः कृतः। तत्र इत्थं कथं भवति? नान्तरीयकतया येषां तत्र आवश्यकता भवति फलतः तेषां विवक्षां विनापि तत्र प्रयोगः कर्तुं शक्यते। भाष्यकारवद् लोकोऽपि तथा दृश्यते। यदा ओदन निर्माणं पाकः तत्र तण्डुलेन भवति
किंतु तेषां तण्डुलानाम् उत्पत्तिः साक्षात् न भवति क्षेत्रेषु। तत्र सः तण्डुलार्थी तत्र शालिकलापं सपललं सतुषम आहरति, अर्थात कृषि भूमौ तण्डुलं केवलं स्वतो न उत्पद्यते, तण्डुलं च तुषयुक्तं भवति, पलालयुक्तं भवति। कृषकः तस्य तुषस्य निर्मोकं विदधाति, पलालस्य अपि तत्र निर्मोकं विदधाति, तत्र दूरीकरणं करोति, अनन्तरं तण्डुलं जायते, तेन ओदनादेः निर्माणं भवितुमर्हति। किन्तु पलालं विना तुषं विना तस्य प्राप्तिः न भवितुमर्हति। तथा नान्तरीयकतया सपलालं सतुषम एव आह्रियते तण्डुलम्। एवमेव वचनप्रयोगोऽपि विभक्तिं विना न भवितुमर्हति कृत्वा तत्र विभक्तिविधानं विधायैव तत्र पदानां प्रयोगः भवति। कश्चित् अन्नार्थी शालिकलापं सपलालं सतुषम आहरति नान्तरीयकत्वात्, स यावद् आदेयं तावत् आदाय तुषपलालानि उत्सृजति। तो सः कृषकः या तत्र शाली ग्राहकः, तो यावत् आदेयं, तो ये आदेयं किं भवति, केवलं तण्डुलमात्रं शालिमात्रम् आदेयं भवति, तावत् आदाय तावत् गृह्णाति, तत्र तुषं पलालं च उत्सृजति। तथा अत्र कश्चन मांसार्थी मांसभोजने युक्तः सः तत्र मत्स्यान् व्यापादयति, किन्तु सः गृह्णाति मत्स्यान् सकण्टकान् सशकलान् आहरति, यतो हि मत्स्याहरणं तत्र तान् विना न भवितुमर्हति। किन्तु सः यावत् आदेयं कण्टकरहितं शकलरहितं तावत् आदीयते, शकलकण्टकानि उत्सृजति। एवम् इहापि नान्तरीयत्वात् बहुवचन निर्देशः क्रियते, किन्तु तत्र बहुत्वम् आवश्यकं न भवति कृत्वा अविशेषेण, अर्थात यत्र बहवः अनुदात्ताः भवन्ति तत्रापि एकश्रुतिविधानं जायते, यत्र द्वौ अनुदात्तौ भवतः तत्रापि एकश्रुतिविधानं भवति, यथा आग्निवेश्य इत्यत्र यत्र च एकः एव अनुदात्तः भवति पचति इत्यादौ तत्रापि एकश्रुति भवति, एवं रूपेण अविशेषेण अत्र भवितुमर्हति। अत्र पुनः अपि आक्षेपः भवति भाष्यकारस्य, अविशेषेण एक श्रुत्यमिति चेत् व्यवहितानाम् अप्रसिद्धिः। यदा अत्र एकश्रुतिः अविशेषेण भवति भवान् कथयति, तत्र यत्र व्यवहितानि पदानि भवन्ति तत्र एकश्रुतिविधानं कथं स्यात्। यथा इमं मे गंगे यमुने सरस्वती शुद्धोत्तरे, अत्र गंगे इत्यस्य सर्वानुदात्त विधानं भवति, अनन्तरं यमुने इत्यस्य तत्र गंगे इति पदं तत्र व्यवधानं भवति। एवं सरस्वती इत्यत्र सर्वानुदात्त विधाने गंगे यमुने इति पदद्वयस्य व्यवधानं भवति। एवं शुतुद्रि इत्यत्र सर्वानुदात्त विधाने गंगे यमुने सरस्वती एतेषां त्रयाणां पदानां तत्र व्यवधानं भवति। अत्र कथं भवितुमर्हति। अत्रोच्यते अनेकमपीति वचनात् सिद्धम्, अनेकमपि एकमपि स्वरितात् परं संहितायाम् एकश्रुतिरिति वक्तव्यम्। अर्थात अनेकमपि एकमपि,
यद्यपि यत्र अनेकमपि एकमपि इत्युक्तं वर्तते, द्वयमपि इति नास्ति, परन्तु एक अपि इति तत्र एकम् इति यद् वर्तते तत्र द्वयम् इत्यस्यापि तत्र बोधकं भवति, उपलक्षकं भवति। तेन अनेकमपि एकमपि द्वयमपि यद्द्वौ द्वौ अपि तत्र स्वरितात्मकं संहिताम् एकश्रुतिविधिः भवति किं वक्तव्यम्? प्रश्नः भवति, स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रे स्वरितानाम् इति बहुवचनस्य निर्देशः भवति। यदा एकमपि अनुदात्तं एकश्रुति स्यात्, द्वयमपि स्यात्, तर्हि सूत्रभेदः करणीयः स्यात्। स्वरितात् संहितायाम् अनुदात्तानां स्वरितात् संहितायाम् अनुदात्तयोः स्वरितात् संहितायाम् अनुदात्तस्य एवं सूत्रभेदः स्यात्। भाष्यकारः समाधानाति यथा न्यासमेव अस्ति, सूत्रभेदः न करणीयः। प्रश्नः भवति, यथा न्यासमेव स्यात् तर्हि स्वरितात् संहिताम् अनुदात्तानाम् इत्र द्वयोः एकश्रुतिविधानं कथं स्यात्? पूर्वं तु अयमेव आक्षेपः भवद्भिः कृतः वर्तते। अथ च विशेषेण इति चेत् व्यवहितानाम् प्रसिद्धिः स्यात्। किं समाधानमत्र भवितुमर्हति? भाष्यकारः कथयति अत्र दोषः नास्ति, सूत्रभेदोऽपि न भवति। तर्हि कथं स्यात्? उच्यते एकशेषनिर्देशः, अनुदात्तानाम् इत्यत्र एकशेषः। कथम् एकशेषः भवति? अनुदात्तस्य अनुदात्तयोः अनुदात्तानाम् इति अनुदात्तानाम्, अर्थात् अनुदात्तस्य इति वर्तते, अनुदात्तयोः इति वर्तते, अनुदात्तानाम् इति वर्तते। एतेषां समेषां तत्र द्वन्द्वस्य प्राप्तिर्भवति, इतरेतरद्वन्द्वस्य तस्य अपवादः भवति एकशेषः, तत्र एकशेषः भवति। तेन अनुदात्तानाम् इत्यनेन अनुदात्तस्य अनुदात्तयोः अनुदात्तानां समेषां ग्रहणं स्वयमेव भवति। तो एवमपि अत्र किं जातं? षट् अनुदात्तः भवन्ति। अनुदात्तस्य इति एकम् अनुदात्तम्, अनुदात्तयोः इति अनुदात्तद्वयम्, अनुदात्तानामिति न्यूनतः तत्र अनुदात्त्रयम् इति षट् अनुदात्तः भवति। एवमपि षट् प्रभृतीनाम् एव प्राप्नोति। यत्र षट् अनुदात्तः स्युः तत्र स्यात्, यत्र एकः स्यात्, द्वौ वा भवतः त्रयः भवन्ति तत्र तु न स्यात्। तो षट् प्रभृतिः एकः परिसमाप्यते। यतोहि अत्र षट् प्रभृतिः एव तत्र वाक्यस्य परिसमाप्तिः स्यात् इत्यर्थः। यतोहि सविवक्षायाम् एकशेषविधानात् समुदितानां कार्यप्रसङ्गः। अत्र प्रश्नः कथमेवं भूतः सञ्जातः यत् एवं षट् प्रभृतीनां प्राप्नोति, षट् प्रभृतिः एकशेषः परिसमाप्यते। यतोहि अत्र पक्षद्वयं द्वन्द्वविषये, समाहारद्वन्द्वः इतरेतरद्वन्द्वः। समाहारद्वन्द्वे समुदाय परिसमाप्तिर्भवति। एवमेव इतरेतरद्वन्द्वे प्रत्येकं परिसमाप्तिर्भवति। यदा समाहारद्वन्द्वम् अपवादत्वात् प्रबाद्य एकशेषः क्रियते तर्हि समुदाय वाक्य परिसमाप्ति। तन्मत्तैव अयं प्रश्नः एवपि षट्प्रभृतीनाम् एव एषः प्राप्नोति, षट्प्रभृतिः हि एकशेषः परिसमाप्यते। अत्र विचारः भवति, तत्र यतोहि अत्र समाहारद्वन्द्वम् तत्र अवादत्वात् प्रबाध्य अत्र एकशेषः नास्ति। यतोहि एकशेषः सामान्येन
इतरेतर द्वन्द्वे एव भवति इति कृत्वा भाष्यकारः समादधाति प्रत्येकं वाक्य परिसमाप्तिर्दृष्टा इति द्वेकयोरपि भविष्यति। अर्थात तत्र यत्र अनुदात्तस्य इति कथनं तत्रापि भवति स्वरिता संहितायाम् अनुदात्तस्य एकश्रुति भवति। अनन्तरम् अनुदात्तयोः इति वाक्य परिसमाप्तिर्जायते तेन स्वरिता संहितायाम् अनुदात्तयोः एकश्रुतिः भवति। अनन्तरम् अनुदात्तानाम् इत्यत्र वाक्य परिसमाप्तिः जायते स्वरिता संहितायाम् अनुदात्तानाम् एकश्रुतिः भवति। तो एवं प्रत्येकं वाक्य परिसमाप्तेः सत्त्वात् अत्र न कश्चन दोषः समेषामपि वाक्यानां विचारः भवति। तेन इमं मे गंगे यमुने सरस्वती शुतुद्रि इत्यापि अनुदात्तानां विधि पक्षं मत्वा तत्र समाधानं भवितुमर्हति। आग्निवेश्यः इत्यत्र अनुदात्तयोः इति पक्षं मत्वा समाधानं भवितुमर्हति। पचति इत्यादौ अनुदात्तस्य इति पक्षं मत्वा समाधानं भवति। अतः सर्वेऽपि पक्षाः समाहिताः भवन्ति। अनया तत्र भाष्य व्याख्याया इति वक्तुं शक्यते। अनन्तरं सूत्रं भवति अपित्तो एकाल प्रत्यय। एतत् सूत्रं प्रसिद्धं वर्तते। भवन्तः तत्र लोकसिद्धान्तकौमुद्यामपि एतत् सूत्रं पठितवन्तः सन्ति। एतत् सूत्रं किं कथयति? अपृक्त एकाल प्रत्ययः। एकाल प्रत्ययः अपृक्त संज्ञकः भवति इति अत्र अपृक्त इतीयं संज्ञा एकाल यः प्रत्ययः तस्य भवति। अत्र एक शब्दः एक संख्यावाची नास्ति अपितु असहायवाची वर्तते। असहायवाची एक शब्दः। अतः अत्र एवं भूतः यः यस्य कश्चन अन्यः सहायः नास्ति एवं भूतः असहाय यः अल् भवति तस्य अपृक्त संज्ञा भवति इति तात्पर्यं जायते। यथा तत्र घृतस्पृक् इत्यत्र घृतं स्पृशति इति घृतस्पृक् तत्र क्विन् प्रत्ययः भवति। क्युप् प्रत्ययः क्युप् च इति सूत्रेण क्युप् इत्यस्य पकारस्य हलन्त्यमित्रेण ककारस्य लशक्व तद्धिते लशक्व तद्धितः एकोत्तद्धिते इति सूत्रेण विघटका यः इकारः तस्य उद्देश्यः नासिक इति सूत्रेण वकारः अत्र अवशिष्यते स असहायः भवति। तस्य अनेन सूत्रेण अपृक्त संज्ञा भवति। वेरपृक्तस्य इति सूत्रेण तस्य लोपः जायते। एवमेव अर्धभाग पादभाग अर्धं भजति इति अर्धभाग पादं भजति इति पादभाग अत्र भजेर्णुः इति सूत्रेण णुः प्रत्ययः भवति। अत्र नकारस्य चुटु इत्यनेन इकारस्य उद्देश्यः नासिक इत्यनेन अवशिष्टः यः वकारः तस्य अनेन अपृक्त संज्ञा भवति। वेरपृक्तस्य इति सूत्रेण अत्र लोपः भवति। एवम् एतस्य बहूनि उदाहरणानि भवन्ति। अत्र भाष्यकारः एतस्मिन् विषये किं विचारति तावत् विचारयामः। अत्र अपृक्त एकाल प्रत्ययः इति सूत्रे अल् इत्यस्य ग्रहणं वर्तते। किन्तु अल् इति ग्रहणेन अचामपि ग्रहणं भवति हलामपि ग्रहणं भवति। अचाम अपृक्त संज्ञायाः किमपि प्रयोजनं न दृश्यते इति कृत्वा अत्र अल् ग्रहणस्य आवश्यकता नास्ति। सर्वत्र अपृक्त इति पदेन प्रायः हलामेव ग्रहणं क्रियते। यथा उदाहरणत्रये
तस्य स्वरूपं दर्शितं वर्तते तथैव अन्यत्रापि दृश्यते। यतो हि तत्र हलङ्ग्याभ्यो दीर्घास्तुतिस्य वृत्तं हल एतत् सूत्रम् अपृक्तस्य हलः लोपं विदधाति एवं वेर पृक्तस्य अपृक्तस्य वकारस्य लोपं विदधाति। तो तत्र एवं भूतेषु सूत्रेषु अपृक्तसंज्ञायाः प्रयोजनं वर्तते। अचः अपृक्तसंज्ञकस्य लोपादिकार्यविषये किमपि तत्र प्रयोजनं न दृश्यते इति कृत्वा अत्र अलग्रहणस्य प्रयोजनं नास्ति, फलतः अत्र हल इत्यस्य ग्रहणं करणीयम्। अपृक्तसंज्ञायां हल ग्रहणं स्वादिलोपे हलः अग्रहणार्थम्। अपि च अत्र लाघवोऽपि भवति। कः लाघवः? लाघवः भवति यदा अत्र अपृक्त एकाल प्रत्ययः इति विषये इति जगह इति स्थाने अपृक्त एक हल प्रत्ययः एवं रूपेण क्रियते। तो यह एक हल रूपः प्रत्ययः तस्य अपृक्त संज्ञावत् इति क्रियते। तेन अपृक्त संज्ञायां विषये हलङ्ग्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इत्यत्र यद् द्वितीयं हल ग्रहणं वर्तते तत् हल ग्रहणस्य प्रयोजनं न भवति। अत्र लाघवोऽपि भवति। अनया रीत्या अपृक्त संज्ञायां हल ग्रहणं कर्तव्यम्। एक हल प्रत्ययः अपृक्त संज्ञो भवति इति वक्तव्यम्। प्रयोजनं किं भवति? स्वादिलोपे हलः अग्रहणार्थम्। स्वादि यथा सूतिसि इति तत्र लोपः भवति हलङ्ग्याभ्यो दीर्घात् सुतिस्य पृक्तं हल सूत्रे। तत्र अपृक्तं हल इत्यत्र हल ग्रहण द्वितीय हल ग्रहणस्य प्रयोजनं न भवति, अर्थात् तत्र लाघवो जायते। तो स्वादिलोपे हलः ग्रहणार्थम् एवं स्वादिलोपे हलः ग्रहणं न कर्तव्यं भवति। हलङ्ग्याभ्यो दीर्घात् सुतिस्य पृक्तम् इत्येव सूत्रं स्यात्। हल इति तत्र योजनं नास्ति, अपृक्तस्य इत्येव सिद्धं स्यात्। तत्रोच्यते अणयोर्लुगार्थम् अलग्रहणम्। यत्र अण् प्रत्ययस्य लुग् भवति यत्र इञ प्रत्ययस्य लुग् भवति तदर्थम् अलग्रहणम् आवश्यकं भवति। यतो हि अत्र यत् सूत्रं वर्तते तत्र तद्धित प्रकरणे भवन्तः गच्छन्तु। तद्धित प्रकरणे किमस्ति? यत्र एकं सूत्रं वर्तते यत्र ञ इत्यस्य लोपः भवति, इञ इत्यस्य लोपः भवति, कदाचित् अण् इत्यस्यापि लोपः भवति। तदर्थं तस्य अपृक्त संज्ञा विधानाय एतत् सूत्रम् आवश्यकम्। तत्र सूत्रं वर्तते ययोश्च एकं सूत्रं। गोत्रे यद् ययन्तम् अयन्तं च तद् अवयवयोः एतयोः अर्थात् य अय इत्यनयोः लुक् भवति। एवमेव तत्र अन्यत्रापि तत्र अण् इत्यस्यापि लुग् भवति। तत्र सूत्रं वर्तते ण्यक्षत्रियार्षयितोः यूनि लुग् अणियोः एतत् सूत्रं वर्तते। अत्र एतत् सूत्रं यद् वर्तते तत् किं करोति? एतत् सूत्रं कथयति यत् ण्य प्रत्ययन्तात् क्षत्रिय गोत्र प्रत्ययन्तात् ऋष्यभिधायिनो गोत्र प्रत्ययात् इतश्च परयोर् युवाभिधायिनो अणियोर् लुक् स्यात्। कौरव्यः पिता कौरव्यः पुत्रः स्वफलकः पिता एवं रूपेण तत्र उदाहरणं दत्तं वर्तते। तो अत्र अण् इत्यस्य
इ इत्यस्य यत् लुक् भवति तत् अपृक्त स्वरूपमेव तस्य भवति, अपृक्तम् एव भवति, अर्थात् केवलम् तत्र अल् मात्रं वर्तते। अनयोः लुक् न स्यात् अनया रीत्या, तेन अपृक्त संज्ञा तेषां तदर्थम् आवश्यकी वर्तते। अपृक्तस्य इत्येव सिद्धम्, क्षत्रियार्षणितो योनि लुगणयोः इति अपृक्तस्य इत्येव से, अर्थात् अपृक्तस्यैव अणि इत्यस्य इय इत्यस्य तत्र लुक् भवति। अत्रोच्यते अणयोर्लुगर्थमिति चेत् णेति प्रसंगः, अर्थात् यदा अणयोर्लुगर्थं तत्र एतत् सूत्रं वर्तते तो अपृक्तयः अण् अपृक्तयः तत्र इयतस्य लुक् भवति। तर्हि अणित्यत्र किम् अवशिष्यते, केवलम् अमात्रम् अवशिष्यते। णकारस्तु अनुबन्धः तस्य लोपः स्वयमेव भवति, यतोहि निरनुबन्धकस्यैव ग्रहणं जायते। अन्या रीत्या यत्र ण प्रत्ययः तत्रापि णकारः अनुबन्धः, यथा अणित्यत्र णकारः अनुबन्धः तथैव ण इत्यत्रापि ण प्रत्ययेपि णकारः अनुबन्धः। तर्हि यथा अणित्यस्य किं तात्पर्यम्, णकारेत् संज्ञा विशिष्टः अ इति। अणित्यस्य अर्थः कः भवति, णकारित संज्ञा विशिष्टः अ इति। एवमेव ण इत्यस्यापि स एव अर्थः, णकारित संज्ञकः णकारित संज्ञा विशिष्टः अ इति। तर्हि अणि इत्यनेन यथा णकारित संज्ञा विशिष्टस्य अकारस्य ग्रहणं भवति तथैव ण प्रत्ययस्यापि तथैव ग्रहणं स्यात्। फलतः फाणटा हृतेः अपत्यं माणवकः फाणटा हृतः अत्रापि ण प्रत्ययस्य लोपः स्यात् इति वक्तुं शक्यते। अत्र उच्यते अत्र दोषः नास्ति, ण वचन सामर्थ्यात् न भविष्यति, यतोहि ण प्रत्ययस्य यत् विधानं वर्तते चेत् तस्य लोपः स्यात्, ण विधानमेव अनर्थकं स्यात्। फलतः ण विधान सामर्थ्यात् तस्य लोपः न जायते। इत्थम् एवं बहुतः कश्चन विचारः तत्र भवति, अग्रेपि भूयान् विचारे तस्मिन् सूत्रे वर्तते। समयस्य अभावात् तत्रैव अस्माभिः विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।